ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसतनु दिव्यसेमहि देवहितं जदायुः सतमिन्दु सरदो अस्ति देवाजत्रा दशकराजरसन्तनूनाम् पुत्रासो प्रपितरो भवन्ति मानो मर्यारीरिकता युर्गन्तोः आदितिर्द्यौरादितिरन्तरिक्षमादितिं माता सपिता सपुत्रः विश्वे देवा आदितिः पञ्चजना आदितिर्जातमादितिर्जनित्वं द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोकदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुख शान्तिर्भवतु।